जयतु श्रीरामः। वयमिदानीं सरयूनद्याः तटे स्मः। सरयूनद्याः बृहद्गात्रं दर्शनं कुर्मः। सरयू नदीतीरे सकृत रामायणस्य स्मरणं कुर्मः। सत्यं कथयामि यत् मम जीवने ऐदं प्राथम्येन यदा रामायणं पठनं प्रारम्भं कृतवान्, यदा किष्किन्धाकाण्डसन्दर्भे मातुः आभरणानि आनीय यदा हनुमान् दर्शयति तदा लक्ष्मणः यद्वदति तत् श्लोकं दृष्ट्वा पठित्वा पुलकितगात्रोऽहं। कुत इत्युक्ते कीदृशी अस्माकं परम्परा। लक्ष्मणः स्वभ्रातृजायाः मुखमपि न दृष्टवान् इति तत्र श्लोके वर्णयति। तत्र वदति, यदा रामः पृच्छति लक्ष्मणम् एतानि आभरणानि सीतायाः एव खलु इति, तदा लक्ष्मणः वदति, नाहं जानामि केयूरे नाहं जानामि कुण्डले नूपुरे त्वभिजानामि नित्यं पादाभिवन्दनात् इति। तत् श्लोकं यदा अहम् अपठम् अत्यन्तं मनः प्रफुल्लितं। कुतो इत्युक्ते कीदृशी परम्परा अस्माकं परम्परा कुत्र गच्छति इत्यतः नास्तिको वा भवतु आस्तिको वा भवतु सकृत् जीवने सकृत् रामायणम् अवश्यं पठनीयमिति तेन श्लोकेन ज्ञायते इत्यतः तत् श्लोकम् अवश्यम् अस्माभिः सुवर्णाक्षरैः लिखितव्यं भवति। तादृशश्लोकाः रामायणे विरलाः बहवः सन्ति। तस्य उट्टङ्कनमपि मया यथायोग्यं क्रियते। समयानुगुणं सकृत् तादृशश्लोकानामपि अध्ययनं कर्तुं वयं प्रयत्नं कुर्मः। जयतु श्रीरामः, जयतु भारतं, जयतु संस्कृतम्।